इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको युवराज भट्टराई। आदौ मुख्यवार्ताः। विकसित भारत संकल्प यात्रायाः लाभार्थिभिः समं सम्भाषणम् आचरति प्रधानमन्त्री श्री नरेन्द्र मोदी। प्रधानमन्त्री अद्यारभ्य त्रिदिवसीय गुजरात यात्रायां भविष्यति। असौ तत्र ऐषमः वाइब्रेंट गुजरात ग्लोबल समिट इति वैश्विक शिखर सम्मेलनम् उद्घाटयिष्यति। विगतेषु 9 वर्षेषु जनौषधि केन्द्राणां कारणेन समस्त देशे निर्धनानां प्रायः 26 सहस्रकोटि रूप्यकाणां जातं रक्षणम् इति ब्रूते केन्द्रीय गृहमन्त्री अमित शाह। प्राकृतिक तैल वा तेन्धन निगमेन ONGC इत्यनेन बंगालखात्यां गहन समुद्रस्य प्रमुख परियोजनान्तर्गतं तैलोत्पादनं समारब्धम्। अपि च ऐषमः एशिया महाद्वीपीय राइफल पिस्टल चेति भुशुण्डिका लक्ष्यवेदन ओलम्पिक समर्हणीयता प्रतियोगितायां भारतस्य लक्ष्यवेदकैः अधिगतं स्वर्णपदकम्। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा श्री नरेन्द्र मोदिनः प्रशासनस्य विकसित भारत संकल्प यात्रायाः माध्यमेन केन्द्रस्य सर्वासां योजनानां समग्र लाभः जनेषु प्रापणस्य अस्ति लक्ष्यम्। अद्य मध्याह्ने वीडियो कॉन्फरेंसिंग इति दृश्य श्रव्य माध्यमेन विकसित भारत संकल्प यात्रायाः लाभार्थिभिः साकं सम्भाषणम् आचरता श्री मोदिना प्रोदितं यत् सर्वकारः समाजस्य अन्तिमं जनं यावत् सम्प्राप्य सर्वकारीय योजनाभिः सह तान् संयोजयति। अमुना भणितं यत् विगत 9 वर्षेषु केन्द्र प्रशासनस्य कल्याणकर योजनाभिः कोटि कोटि जनानां जीवनं सुगमं जातमस्ति। प्रधानमन्त्री प्रत्यपादयत् यत् ग्रामाः भवेयुः उत वा नगराणि, सर्वेषु स्थलेषु विकसित भारत संकल्प यात्राम् अभिलक्ष्य जनमानसेषु उत्साहः दरीदृश्यते। अमुना प्रोक्तं यत् एतस्याः यात्रायाः बृहत्तमः उद्देश्यः एतदेव अस्ति यत् सर्वकारीय योजनानां लाभात् न केऽपि जनाः वञ्चिताः भवेयुः। श्री मोदी प्रोदयत् यत् विकसित भारत संकल्प यात्रा प्रकल्पेन 2-3 दिनेभ्यः पूर्वं 50 दिनानां यात्रा सम्पूरिता अस्ति। अथ चास्यां यात्रायां 11 कोटिकैः जनैः प्रतिभागिता कृता। विकसित भारत संकल्प यात्रा केन्द्र सर्वकारस्य प्रमुख योजनानां विषये सूचना प्रदानार्थं समस्ते देशे आयोज्यते। अस्याः यात्रायाः माध्यमेन सर्वकारः सुनिश्चितीकरोति यत् समयबद्धरीत्या एतासां योजनानां लाभः सर्वेभ्यो लक्षित लाभार्थिभ्यः प्राप्तः भवेत्। विगते वर्षे नवंबर 15 अस्याः यात्रायाः समारम्भः जातः आसीत्। तदनु प्रधानमन्त्री देशस्य पृथक् पृथक् भागानां विकसित भारत संकल्प यात्रायाः लाभार्थिभिः साकं नियमितरूपेण सम्भाषणम् आचरति। अस्याः यात्रायाः उद्देश्यः जनेभ्यः प्रधानमन्त्री उज्ज्वला योजना, प्रधानमन्त्री आयुष्मान भारत, प्रधानमन्त्री आवास योजना सन्निभानां केन्द्र सर्वकारस्य विभिन्नानां जन कल्याणकर योजनानां सूचना प्रदानेन साकं तेभ्यः योजनानां लाभ प्रापणमस्ति। प्रधानमन्त्री श्री मोदी अद्यारभ्य त्रिदिवसीय गुजरात यात्रायां भविष्यति। असौ तत्र ऐषमः वाइब्रेंट गुजरात ग्लोबल समिट इति वैश्विक शिखर सम्मेलनस्य उद्घाटनं करिष्यति। प्रधानमन्त्री मोदी श्वः तत्र वैश्विक नेतृभिः समं द्वैपाक्षिकं परस्परं मन्त्रणोपवेशनमपि आचरिष्यति। मन्त्रणोपवेशनमिदं गान्धीनगरस्य महात्मा मन्दिरे आचरिष्यति। असौ श्वः एव तत्र गुजरात वैश्विक व्यापार प्रदर्शनमपि उद्घाटयिष्यति। ध्येयमस्ति यत् यद्यपि सम्मेलनम् इदं श्वः समारभते तथापि वाइब्रेंट गुजरात ग्लोबल समिट इति वैश्विक शिखर सम्मेलनस्य औपचारिक उद्घाटन समारोह बुधवासरे आयोजयिष्यते। अत्रान्तरे मोदिना विश्वस्य प्रतिष्ठितानां व्यापारिक समवायानां गणमान्यैः मुख्य कार्यकारी अधिकारिभिः साकमपि परस्परं सहयोगाचरण विषये मन्त्रणाः विधास्यन्ते। ततश्च श्री मोदी वैश्विक फिनटेक नेतृत्व मंचे व्यापार जगतः प्रमुखैः जनैः साकं चर्चाः अपि विधास्यति। केन्द्रीय गृह सहकारिता मंत्री श्री अमित शाह प्रावोचत् यत् विगत 9 वर्षेषु जनौषधि केन्द्राणां कारणेन समस्तेऽपि देशे निर्धनानां प्रायः 26 सहस्रकोटि रूप्यकाणां रक्षणं जातमस्ति। असौ अद्य नवदिल्ल्यां विज्ञान भवने आयोजितं पैक्स इति प्राथमिक कृषि ऋण समितीनां सम्मेलनं सम्बोधयति स्म। श्री शाह प्रोदयत् यत् पूर्व प्रधानमंत्री जनौषधि केन्द्रेभ्यः अधिकांशाः नगर वास्तव्याः निर्धनाः जनाः एव लाभान्विताः
जायन्ते स्म, यतोहि औषधं नगरीय क्षेत्राणां लाभार्थिभ्यः एव उपलब्धं कार्यते स्म, किन्तु सम्प्रति ग्रामीण क्षेत्राणां जनेभ्यः अपि अल्पमूल्येषु औषधानि प्रदीयन्ते। अस्मिन् अवसरे रसायनोर्वरक मन्त्री मनसुख माण्डविया प्रत्यपादयत् यत् विगत कतिपय मासेषु 4,000-अधिकाः प्राथमिक कृषि ऋण समितयः अन्तर्जाल माध्यमेन पञ्जीकृताः सन्ति। अमुना प्रोक्तं यत् 300-200 मितादपि अधिकाः समितयः प्रारम्भिक रूपेण स्वीकृताः सन्ति। एतेषु 500 मिताभिः समितिभिः जनौषधि केन्द्राणि सन्ति समारब्धानि। अस्मिन् अवसरे प्रधानमन्त्री जनौषधि केन्द्राणां सञ्चालकानां 5 राज्याणां समितिभ्यः स्टोर कोड इति भण्डारण केन्द्रस्य कूटसङ्ख्याः अपि प्रदत्ताः सन्ति। सहकारिता राज्यमन्त्री VL वर्मा, सहकारिता सचिवः ज्ञानेश कुमारः, औषधि सचिवः अरुणीश चावला अपि अस्मिन् अवसरे तत्र उपस्थिताः आसन्। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज ऑन AIR चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। प्राकृतिक तैलवात्यन्धन निगमेन ONGC इत्यनेन बंगालखात्यां गहन समुद्रस्य प्रमुख परियोजनान्तर्गतं शिला तैलोत्पादनं समारब्धम्। ONGC इत्यनेन क्लस्टर इत्याख्यायाः द्वितीय परियोजनायाः अन्तर्गतं तैलोत्पादनम् आरब्धमस्ति। निगमेन शनैः तैलोत्पादनस्य वृद्धिरपि करिष्यते। सामाजिक संजालीय संदेशे प्राकृतिक शिला तैलवात्यन्धन मन्त्री हरदीप सिंह पुरी प्रोक्तवान् यत् तैलोत्पादनं प्रतिदिनं 45,000 वैरल परिमाणात्मकं सहैव वात्युत्पादनं च प्रतिदिनं 10 कोटि घनमीटरादपि अधिकं भविष्यति इति आशास्यते। अनया परियोजनया राष्ट्रिय तैलोत्पादने 7% यावत् वृद्धिः संभाव्यते। बांग्लादेशे अवामी लीग प्रमुखा शेख हसीना पुनरपि बांग्लादेशस्य प्रधानमन्त्री प्रचिता। बांग्लादेशस्य वर्तमान प्रधानमन्त्री अवामी लीग प्रमुखा च शेख हसीना पञ्चम कार्यकालार्थं पुनः प्रचिता वर्तते। 99,200 मितानाम् आसनानां निर्वाचनमध्ये साम्प्रतं यावत् 24,200 मितानामेव आसनानां परिणामः घोषितः अस्ति। तेषु आसनेषु अवामी लीग दलेन 65,200 मितानि आसनानि सन्ति विजितानि। तत्रैव जतीया पार्टी इति दलेन 9 आसनानि विजितानि सन्ति। एवमेव तेषु आसनेषु अवामी लीग दलेन 65,200 मितानि आसनानि विजितानि सन्ति। केन्द्रीय गृहमन्त्री अमित शाह श्वः जम्मू कश्मीर यात्रां विधास्यति। यात्रावधौ श्री शाह नैकेषु विकास सम्बद्ध कार्यक्रमेषु भागं भजिष्यति। सहैव तत्र नगरीय ई-बस सेवायाः सञ्चालनस्य कृते अपि हरित पताकां प्रदर्शयिष्यति। श्री अमित शाह जम्मू कश्मीरस्य व्यापक विकासार्थं समीक्षोपवेशनस्य अध्यक्षतां करिष्यति। श्री शाह विकसित भारत संकल्प यात्राम् आदाय तत्र जम्मू नगरस्य गुल्शन प्रांगणे एकां जनसभामपि सम्बोधयिष्यति। श्री अमित शाह तत्र नैकासां विकास परियोजनानां शिलान्यासं करिष्यति। सहैव असौ तत्र सर्वकारीय वृत्तिषु नियुक्तेभ्यः नवयुवकेभ्यः नियुक्तिपत्रमपि समर्पयिष्यति। इंडोनेशियायाः राजधान्यां जकार्तायाम् आयोजितायाम् ऐषमः एशिया महाद्वीपीय राइफल पिस्टल चेति भुशुण्डिका लक्ष्यवेधन ओलम्पिक समर्हणीयता प्रतियोगितायां भारतस्य लक्ष्यवेधकैः अधिगतं स्वर्णपदकम्। जकार्तायां भारतस्य लक्ष्यवेधकैः पुरुषाणां 10 मीटर दूरतामितायाम् एयर पिस्टल इति स्पर्धायां स्वर्णपदकम् अधिगतम्। वरुण तोमरः, अर्जुन सिंह चीमा, उज्ज्वल मलिकः च शीर्षस्थानम् अधिरोढुं 70,700 मितान् अंकान् समधिगतवन्तः इति वार्ताः।